प्रणम्य रमणं लक्ष्म्याः पूर्णबोधान् गुरूनपि व्याख्यां तत्त्वविवेकस्य करिष्यामो यथामति। इदानीं पूर्वं तत्र उक्तं परमात्मनः तत्र देवदत्तस्य इदं कृतं ज्ञानं भवति इति ज्ञानं भवति वा न वा इति। न भवति इति अङ्गीकारे असर्वज्ञत्वापत्ति, भवति इति अङ्गीक्रियमाणे तथा च ज्ञानं यदापि विषयविशिष्टमेव प्रतिभासते। तथा च ईश्वरस्य देवदत्तस्य इदं रजतम् इति ज्ञानमस्ति इति ज्ञानं भवति चेत् तत्र इदं रजतम् इति देवदत्तस्य ज्ञानमस्ति, तज्ज्ञानम् ईश्वरज्ञानस्य विषयः। तज्ज्ञानं विषयविशिष्टमेव प्रतिभासते इति कारणेन ईश्वरज्ञानस्य यथा देवदत्तस्य इदं रजतम् इति ज्ञानं विषयः भवति तदैव शुक्तिकारजतमपि विषयः भवति। तेन ईश्वरज्ञानस्य विषयः प्रमायाः विषयः शुक्तिरजतं भवति इति कारणेन तदपि तत्त्वं स्यात् इत्याक्षेपः कृतः। तस्य समाधानम् इदानीं वदति इति चेन्न यत् प्रमया अस्ति इति विधीयते तत् प्रमेयम् इत्यङ्गीकारात्। यत् अस्ति इति आकारेण प्रमा भवति चेदपि अस्ति इत्याकारेण प्रमा इति यत् विधानं भवति। तत्र पेज् नम्बर् सूचयतु आचार्य। 260 इदानीं टीकापङ्क्ति तु 261 अस्ति। 261 अस्ति, तत्र 6 लैन् अस्ति टीकायाम्। इदानीं श्रीनिवासतीर्थटिप्पणी अस्ति 264। तर्हि यत् प्रमेयमिति तत्र अस्ति इत्यनेन प्रकारेण यत् प्रमया विधीयते सत्ताविशिष्टतया बोध्यते। तत्र यत् प्रमया विधीयते इत्यस्य कः अर्थः नाम अस्ति इत्यनेन प्रकारेण सत्ताविशिष्टतया बोध्यते। अस्ति इति प्रकारेण यदि यस्य कस्यापि प्रमापदार्थस्य अस्तित्वं ज्ञानं भवति चेत् तदेव प्रमेयं भवति। नास्ति इति प्रकारेण वा अथवा अयम् एतादृशरूपेण कथयति इति अनुवादरूपेण वा यस्य कस्यापि ज्ञानं भवति चेत् तत् प्रमेयं न भवति। अस्ति इत्यनेन प्रकारेण प्रमायाः अस्तित्वज्ञानं भवेत्, तदेव प्रमेयं भवति। नास्ति इति प्रकारेण वा अनुवादरीत्या वा यदि कस्यचित् वस्तुनः ज्ञानं भवति चेत् तत् प्रमेयं न भवति। इदानीम् ईश्वरप्रमा यदस्ति तत् प्रमा तु शुक्तिरजतम् अस्ति इति शुक्तिरजतस्य अस्तित्वं न विधास्यति। शुक्तिरजतम् अस्ति इति शुक्तिरजतस्य अस्तित्वं न विधास्यति। किमर्थम्? ईश्वरस्य शुक्तिरजतम् अस्ति इति ज्ञानम् अभवत् वा? न। येन रूपेण अभवत्? तत्र टीकापङ्क्त्यां निरूप्यते किन्तु भ्रान्तोऽयं शुक्तिकाशकलं कलधौततया कल्पयति इति अनुवादरूपैव। ईश्वरः कथं जानाति? अयं देवदत्तः शुक्तिकाशकलं नाम शुक्तिकां रजतरूपेण जानाति अथवा शुक्तिकां रजतरूपेण भ्राम्यति इति रूपेण ईश्वरस्य ज्ञानमस्ति। न तु इदं रजतम् इति ज्ञानं नास्ति ईश्वरस्य। अथवा इदं रजतमस्ति इति अस्तित्वप्रकारेण ईश्वरस्य ज्ञानं नास्ति। ईश्वरस्य ज्ञानं कथमस्ति? अयं देवदत्तः शुक्तिकां रजतरूपेण भ्राम्यति इत्येव ज्ञानमस्ति। तथा च यत् प्रमेयं भवति अस्ति इति प्रकारेण यदि यस्य कस्यापि अस्तित्वज्ञानं भवति चेत् तत् प्रमेयं भवति। अनुवादरूपेण यस्य कस्यापि ज्ञानं भवति चेत् तत् प्रमेयं न भवेत्। तथा च अत्र ईश्वरप्रमायाः शुक्तिरजतादिकं विषयं भवति चेदपि अस्ति इति प्रकारेण तत् विधानरूपेण विषयं न भवति इति कारणेन तत् प्रमेयः न भवति। तथा च प्रमेयं नाम किम्? अस्ति इति प्रकारेण अस्तित्वबोधकं ज्ञानम् अस्तित्वोद्बोधकं भवेत् प्रमेयं। प्रमा नाम ज्ञानं, तस्य विषयः कथं भवेत्? ज्ञानस्य विषयः अस्ति इति प्रकारेण भवेत्। अस्ति इति प्रकारेण अस्तित्वबोधकं भवेत्। तथा च अत्र प्रमया कथं न ज्ञानं भवति? शुक्तिरजतादिकम् अस्ति इति ज्ञानं न भवति। तथा यदि भवेत्
तर्हि ईश्वरप्रमायः शुक्तिरजतमपि विषयः इति स्यात्। परन्तु तथा न भवति। शुक्तिरजतम् अस्ति इति ज्ञानं नास्ति ईश्वरस्य। परन्तु सः किं जानाति, अयं देवदत्तः शुक्तिकां रजतरूपेण जानाति इति अनुवादरूपेण एव सः गृह्णाति। अनुवादरूपेण गृह्णाति इति कारणेन शुक्तिरजतादिकं प्रमाविषयः अथवा प्रमेयः भवेत् इति नास्ति। तदेव तत्र तत् श्रीनाथतीर्थटीकायाम् उक्तं। तथा च भ्रान्तनिष्ठ ज्ञानविषयतया ईश्वरप्रमाय विषयीक्रियमाणस्यापि शुक्तिरजतस्य, शुक्तिरजतम् इदानीं कथं विषयीक्रियते, भ्रान्तः यः अस्ति देवदत्तः तस्य ज्ञानमस्ति इदं रजतमिति, तस्मिन् ज्ञाने विषयः भवति शुक्तिरजतादिकम्। तथा च भवन्तः किम् उक्तवन्तः, ईश्वरप्रमायः विषयः देवदत्तस्य इदं रजतम् इति ज्ञानं, तस्मिन् ज्ञाने शुक्तिरजतादिकं विषयं भवति। देवदत्तस्य ज्ञानम् ईश्वरप्रमायः विषयः चेत् देवदत्तज्ञाने विषयीभूतः शुक्तिरजतादिकमपि ईश्वरप्रमायः विषयः भवति इति। तथा तेन प्रकारेण तथा ज्ञानान्तरद्वारमन्तरेण साक्षात् विषयः न भवति। साक्षात् अस्ति इति शुक्तिरजतम् ईश्वरज्ञानस्य विषयः न भवति। मध्ये अन्यत् एकं ज्ञानमस्ति, देवदत्तस्य इदं रजतम् इति ज्ञानमस्ति, तस्मिन् ज्ञाने विषयः शुक्तिरजतादिकम्। इदं ज्ञानं प्रमायः विषयः, ईश्वरप्रमायः विषयः। देवदत्तस्य रजतं रजतम् इति ज्ञानम् ईश्वरप्रमायः विषयः, तस्य ज्ञानस्य शुक्तिरजतादिकं विषयमिति परम्परा अस्ति। साक्षात् तत्र ईश्वरप्रमायः शुक्तिरजतादिकं विषयः न भवति। तथा अस्ति इति प्रतीयमानत्वम् एव प्रमेयत्वम्। अत्र तु अस्ति इति प्रतीयमानत्वं नास्ति शुक्तिरजते। किमर्थम्, ईश्वरप्रमा कथं नास्ति, शुक्तिरजतादिकम् अस्ति इति न गृह्णाति रजतं, शुक्तिरजतं। परन्तु अयं देवदत्तः शुक्तिकां रजतत्वेन जानाति, रजतरूपेण जानाति अथवा रजतरूपेण भ्राम्यति इत्येव अनुवादरूपेणेव ईश्वरः गृह्णाति इति कारणेन अनुवादरूपेण बोधः यस्य पदार्थस्य भवति अथवा निषेधरूपेण बोधः यस्य पदार्थस्य भवति, सः पदार्थः प्रमेयः इति प्रमेयत्वं तस्मिन् न भवति। अतः तस्मिन् प्रमेयत्वमपि नास्ति शुक्तिरजते, अतः अतिव्याप्तिः नास्ति। तथा च प्रमाविषयत्वं प्रमेयत्वं शुक्तिकारजते नागतम् इति कृत्वा, लक्षणं नागतम् इति कृत्वा नातिव्याप्तिः। सा अग्रे पुनः पश्यति, प्रश्नं करोति, ननु भ्रमेऽपि इदमिति ज्ञानं तावत् प्रमा। भ्रमे इदं रजतम् इति तत्र अंशद्वयं वर्तते। इदं नाम पूर्ववर्तिपदार्थः। पूर्ववर्तिपदार्थः कः, शुक्तिका खलु। शुक्तिकां दृष्ट्वा सः रजतम् इति ज्ञानं प्राप्नोति। तथा इदम् इत्यंशः कं सूचयति, शुक्तिकां सूचयति। रजतम् इत्यंशः रजतं सूचयति। तत्र इदम् इति यः अंशः अस्ति सः कं सूचयति, शुक्तिकां सूचयति। तथा शुक्तिका एव अस्ति, शुक्तिकामेव सूचयति चेत् सः अंशः प्रमा खलु, यथार्थमेव भवति। किमर्थं यथार्थं नाम किं, यथावत् वस्तुविषयकारित्वं। वस्तु यथा अस्ति तथा तस्य विषयीकरणं करोति चेत् तदा यथार्थं भवति। तर्हि इदमित्यंशः, इदं रजतम् इति अंशद्वयं वर्तते तस्मिन् ज्ञाने। तत्र इदमित्यंशः सः कं सूचयति, शुक्तिकामेव सूचयति। तथा शुक्तिकां सूचयति चेत् शुक्तिका एव अस्ति वस्तुतः तत्र। अतः तस्मिन् अंशे इदम् इति अंशः यः अस्ति सः प्रमा यथार्थं भवति इति पूर्वपक्षी पृच्छति। तदेव तत्र श्रीनाथतीर्थटीकायाम् अस्ति। इदं रूप्यमिति भ्रमस्यापि इदमिति धर्म्यंशे धर्मी भवति इदम् इति अंशः, तस्मिन् प्रमात्वम् अस्ति इति चेत् सिद्धान्ती किं, कः अभिप्रायः भवतः? सिद्धान्ती अविदिताशयः एव पृच्छति। भवतः आक्षेपस्य आशयः मया न ज्ञातः इति पृच्छति। किं तावदपि येन तदರಿಂದ ಆಯಿತು, ಇದಂ ರಜತಂ ಇತಿ ಎಂಬುವಂಥ ಜ್ಞಾನದಲ್ಲಿ ಇದಂ ಎಂಬಂಥ ಅಂಶವು ಯಥಾರ್ಥ ಆಗಿರ್ಬೋದು. ಅದರಿಂದ ಏನಾಯ್ತು ಈಗ, ಕಿಂ ತಾವತಾಪಿ
इति तदा सः पृच्छति इदम् इति अंशः प्रमा खलु तस्मिन् प्रमात्वमस्ति इदमिति प्रमा यदस्ति प्रमायाः विषयः किं भवति ರಜತಮಿತಿ ಅಪರ ಅಂಶ ಎಂಬುವಂತಹ ಏನು ಅಂಶ ಇದೆ ಪ್ರಮಾ ಇದೆ ಅದು ಪ್ರಮಾತ್ವ ಇದೆ ಅಲ್ವಾ ಅದರಲ್ಲಿ ಆ ಪ್ರಮಾ ವಿಷಯತ್ವ ಎಲ್ಲಿ ಬಂತು ರಜತ್ವದಲ್ಲಿ ಬಂತಲ್ಲ ಇದಂ ರಜತಂ ಅಂತ ನಾವು ಹೇಳ್ತೀವಲ್ವಾ ವ್ಯವಹಾರದಲ್ಲಿ ಇದಂ ರಜತಂ ಇತಿ ವ್ಯವಹಾರ ಭವತಿ ಖಲು ತಥಾಚ ತತ್ರ ಧರ್ಮೀಯ ಅಂಶ ಏನಿದೆ ಪ್ರಮಾ ಆಗಿದೆ ಪ್ರಮಾ ಅಸ್ತಿ ತತ್ ಪ್ರಮಾ ವಿಷಯತ್ವಂ ಕುತ್ರ ಅಸ್ತಿ ರಜತತ್ವೇ ಅಸ್ತಿ ಅಗ್ರೆ किमस्ति रजतत्वं रजतम् इत्यस्ति तथा च रजतत्वरूपे प्रकारांशे अस्ति अतः पुनः किम् अभवत् प्रमाविषयत्वं प्रमेयत्वं शुक्तिरजते आयातम् इति कृत्वा पुनः अतिव्याप्तिः भवति खलु इति चेत् तदा वदति टीकाकृत्पादाचार्यः न हि तद्विषयः शुक्तिकायां रजतत्वं येन तत्प्रमेयं स्यात् भवान् अत्र कन्फ्यूस् कृतवान् भवन्तमेव किमिति चेत् इदमिति अंशः धर्म्यंशः तस्य विषयः रजतं भवति इति भवान् चिन्तितवान् तथा नास्ति खलु न हि तद्विषयः शुक्तिकायां रजतत्वं येन तत्प्रमेयं स्यात् इदमिति यः अंशः अस्ति सः अंशः कं न विषयीकरोति रजतं न विषयीकरोति शुक्तिकामेव विषयीकरोति अतः स एव तस्य विषयः भवति न तु रजतं तदेव तत्र उक्तम् तद्विषयः इदमिति धर्म्यांश प्रमाविषयः तद्विषय नाम तद्विषय इक्वल टू इदमिति ಧರ್ಮೀಯ ಏನು ಅಂಶ ಇದೆ ಇದಂ ಎಂಬುದಾಗಿ ಧರ್ಮೀಯ ಅಂಶ ಏನಿದೆ ಅದರ ವಿಷಯ ಶುಕ್ತಿಕಾಯಾಂ ಪ್ರಕಾರತ್ವೇನ ಪ್ರತೀಯಮಾನಂ ರಜತತ್ವಂ ಅತ್ರ ಟೀಕಾಯಾಂ ಕಿಮಸ್ತಿ ಶುಕ್ತಿಕಾಯಾಂ ರಜತತ್ವಂ ಅಂತಂದ್ರೆ ಶುಕ್ತಿಯಲ್ಲಿ ಪ್ರಕಾರವಾಗಿ ತೋರುವಂತ ರಜತತ್ವ ಇದಂ ರಜತಂ ಜ್ಞಾನ ಆಗ್ಬೇಕಾದ್ರೆ ಇದಂ ಅನ್ನೋದು ಒಂದು ಅಂಶ ರಜತ ಅನ್ನೋದು ಇನ್ನೊಂದು ಅಂಶ ಅಲ್ಲಿ ಶುಕ್ತಿಕಾದಲ್ಲಿ ರಜತತ್ವವು ತೋರ್ತಾ ಇದೆ ಹಾಗೆ ತೋರೋದ್ರಿಂದಲೇನೆ ಇದಂ ರಜತಂ ಜ್ಞಾನ ಬರುತ್ತೆ ಆಚ ಇಲ್ಲಿ ಯಾವ ಅಂಶದಲ್ಲಿ ಜ್ಞಾನಕ್ಕೆ ಪ್ರಮಿತತ್ವ ಇದೆ ಯಸ್ಮಿನ್ ಅಂಶೆ ಜ್ಞಾನಸ್ಯ ಪ್ರಮಿತತ್ವಂ ವರ್ತತೆ ತಸ್ಯ ಅಂಶಸ್ಯ ಯಹ ವಿಷಯಃ ಅಸ್ತಿ ಸ ಏವ ತದ್ವಿಷಯ ಭವತಿ ಇದಮಿತಿ ಯಹ ಅಂಶ ಅಸ್ತಿ ಸಹ ಪ್रमा किमर्थं भवति इति चेत् तद् सः अंशः वस्तु यथा अस्ति तथा गृह्णाति तथा च इदमित्यंशस्य कः विषयः भवति शुक्तिका विषयः भवति न तु रजत्वं तथा च रजतत्वे अथवा रजते इदमिति धर्म्यांश प्रमा विषयत्वं नास्ति अतः नातिव्याप्तिः तदेव उक्तं यदंशे ज्ञानस्य प्रमितत्वं तदंश विषयत्वमेव भ्रमप्रकारे च रजतत्वे एतदंश विषयत्वाभावात् यदा भ्रमः भवति तदा रजतत्वे इदम् इति ज्ञानविषयत्वं नास्ति तेन कारणेन तत्र इदमिति धर्म्यांशः भवति प्रमा तादृश प्रमा विषयत्वं रजते नास्ति भ्रमस्थले प्रमास्थले अस्ति प्रमास्थले यदि रजतमेव अस्ति तदा इदं रजतमिति ज्ञानं भवति चेत् इदमिति अंशः प्रमा अस्ति इदमिति ज्ञानमपि रजतं विषयीकरोति तत्र रजतमेव अस्ति इदानीं भवान् ज्वेलरी शाप् गच्छति तत्र इदं रजतमिति ज्ञानं भवति चेत् इदमित्यंशः अपि रजतमेव विषयीकरोति तत्रैव रजतमित्यंशः अपि रजते विषयीकरोति अतः इदमिति धर्म्यांश प्रमा विषयत्वं रजते अस्ति परन्तु अत्र शुक्तिकां दृष्ट्वा रजतम् इति ज्ञानं भवति तत्र शुक्तिकांशे प्रमात्वम् अस्ति तादृश प्रमा विषयत्वं शुक्तिकायाम् अस्ति न तु रजते अतः तत्र प्रमा विषयत्वं रजते नास्ति इति कृत्वा अतिव्याप्तिः नास्ति इति परिहारः प्रदत्तः इदानीं पुनः तत्र तस्य पूर्वपक्षिणः भ्रमः पुनः उत्पद्यते किमिति ननु भवान् इदमिति एकं ज्ञानं तथा रजतमिति एकं ज्ञानमिति ज्ञानद्वयं स्वीकरोति वा इदानीं ज्ञानद्वयं स्वीकरोति चेत् अस्मद्विरोधिनां पक्षं भवान् आश्रितवान् इति आक्षेपः भवति तदेव तत्र श्रीनास्ति तथा च ज्ञानद्वयाङ्गीकारे इदमिति प्रत्येकं ज्ञानं रजतमिति प्रत्येकं ज्ञानमिति ज्ञानद्वयं यदि अङ्गीकरोति चेत् तदा आख्यातिपक्षः इति कश्चन पक्षः अस्ति तत्र ज्ञानद्वयं ते अङ्गीकुर्वन्ति सः पक्षः भवता अङ्गीकृतः भवति खलु तदा पक्षं
विरोधी पक्षम् अङ्गीकृतवान् वा भवान् इति आक्षेपं करोति। तदा उच्यते अस्माभिर्ज्ञाने द्वित्वम् अङ्गीकृत्य परिहृतम्, वयं ज्ञानद्वयम् अङ्गीकृत्य अत्र परिहारं न कृतवन्तः। तथा कृतवन्तः चेत् तदा भवान् अख्यातिपक्षम् आश्रितवान् इति दोषं वक्तुं शक्नुयात् भवान्। परन्तु वयं विशिष्टज्ञानम् अत्र अस्ति। विशिष्टज्ञानं नाम किं नाम इदं पदार्थविशेषकं रजतत्वप्रकारकं विशिष्टज्ञानम् एकमेव ज्ञानमस्ति। तस्मिन् ज्ञाने इदम् इति विशेष्यांशः, रजतत्वम् इति प्रकारांशः। तथा विशिष्टम् एकमेव ज्ञानं भवति। एकस्मिन् ज्ञाने अंशत्रयं भवति, विशेष्यः प्रकारः संसर्गः इति। अवगतं वा? विशेष्यः प्रकारः संसर्गः इति एकस्मिन् ज्ञाने अंशत्रयं भवति। संसर्गः नाम सम्बन्धः, इदम् इति विशेषांशः, रजतम् इति प्रकारांशः। तच्च इदं पदार्थविशेषकं रजतत्वप्रकारकं ज्ञानम् इति एकमेव ज्ञानम् अङ्गीक्रियते अस्माभिः। अवगतं वा? तच्च एकज्ञानम् अङ्गीकृत्य तत्र इदमिति यदि विशेषांशः अस्ति अथवा धर्म्यांशः अस्ति तस्य विषयः शुक्तिकायो भवति, रजतं न भवति इत्येव परिहारः क्रियते। अतः ज्ञानद्वयम् अङ्गीकृत्य अस्माभिः परिहारः न कृतः इति कारणेन अस्माकं दोषः नास्ति। तदेव तत्र उक्तं, ननु इदं रजतम् इत्येकमेव ज्ञानं सत्यम्, आम् वयमपि तदेव अङ्गीकुर्मः। अत एव विशिष्टोल्लेखी इदम् अप्रमैव इति उल्लिखितं। विशिष्टमतत्वमेव विशिष्टोल्लेखी इदम् अप्रमैव नाम इदं रजतम्, इदम् अप्रमैव नाम इदं रजतम् इति यत् अस्ति तत्तु विशिष्टोल्लेखी ज्ञानम् अस्ति। तथा च यदा विशिष्टज्ञानम् इति अङ्गीक्रियते अस्माभिः तदा इदमिति अंशः प्रत्येकः, रजतत्वम् इति रजतत्वप्रकारकं रजतत्वं यत् प्रकारतया भासते सः अंशः प्रत्येकः इति यदि विवक्षा क्रियते तदा भवान् अतिव्याप्तिं कथमपि वक्तुं शक्नोति। यदि अंशभेदं यदि वयं नाङ्गीकुर्मः तदा एकमेव ज्ञानं, तत्र अंशेऽपि भेदः नास्ति इत्यङ्गीकुर्मः चेत् भवान् अतिव्याप्तिमपि वक्तुं न शक्नोति। इदमिति धर्मांश प्रमा तत्प्रमायः विषयः रजतम् इति आक्षेपमपि भवान् कर्तुं न शक्नोति। किमर्थम्? एकमेव ज्ञानमस्ति, अंशभेदः एव नास्ति। अच्छा, एकमेव ज्ञानं, तत्र भवतः आक्षेपम् अङ्गीकृत्य अंशभेदविवक्षायां परिहारं दत्तवन्तः इति अभिप्रायः। तदेव तत्र पदच्छेदः कथम्? अत एव विशिष्टोल्लेखी इदम् अप्रमैव इति उल्लिखितं विशिष्टम् अतत्वमेव इति। अतत्वं नाम यथार्थम्। तच्च इदम् अप्रमैव इति नाम पुरोवृत्ति यद् अस्ति तत् इदं रजतम् इति तत् अप्रमा एव इति उल्लिखितं नाम अप्रमाभूतम् इदं रजतम् इति ज्ञानविषयीभूतम्, इदं रजतम् इति यद् अस्ति तत् अप्रमाभूतम् इति ज्ञानविषयीभूतम्। अत एव विशिष्टोल्लेखी इदम् अप्रमैव इति उल्लिखितं विशिष्टम् अतत्वमेव। तद्विशिष्टम् इदं रजतम् इति यद् विशिष्टज्ञानमस्ति तत् अतत्वमेव, अयथार्थमेव भवति इति अभिप्रायः विशेषः। तथा च प्रमाविषयत्वं प्रमेयत्वम् इति यद् लक्षणमस्ति तत् समीचीनमस्ति। तस्मिन् लक्षणे केऽपि दोषाः न सन्ति इति अभवत्। ಆಚಾರ್ಯ, ಇದು ಒಂದು ವಸ್ತುವಿಗೆ ಮತ್ತೆ ಪ್ರತ್ಯಕ್ಷ ಕಿರಣಗಳಿಗೆ ಇದು ದೃಶ್ಯತ್ವ ಅಂತೇಳಿ ಅಂದ್ರೆ ಪ್ರಮೇಯ ಆಗ್ಬೇಕಿದ್ರೆ ದೃಶ್ಯತ್ವ ಕನೆಕ್ಷನ್ ಸನ್ನಿಕರ್ಷ ಆಗ್ಬೇಕು. ಇಲ್ಲಿ ಸನ್ನಿಕರ್ಷ ಇಲ್ಲ ಅಂತ ರಜತಕ್ಕೆ, ಅದಕ್ಕೆ ಇದಮ್ ಅನ್ನೋದು ಪುರವರ್ತಿ ಅದು ಪ್ರಮೇಯ ಅಲ್ಲ ಅಂತನ. ಹಾಗಾಗಿ ದೃಶ್ಯತ್ವ ಪ್ರಮೇಯ, ಇದಮನ್ನೋದು ಪ್ರಮಾ, ಇದಮನ್ನೋದು ಜ್ಞಾನ ಅಲ್ವಾ, ಅದು ಪ್ರಮಾ. ಹಾಗಾಗಿ ಅದು ಪ್ರಮಾ. ಅದು ಯಾಕೆಂದ್ರೆ ಇದಮನ್ನೋದು ಪ್ರಮಾ. ಅದು
ಯಾಕೆ ಅಂತಂದ್ರೆ ಇದಮ್ ಅನ್ನೋ ಜ್ಞಾನ ಯಾವ್ದನ್ನ ಸೂಚಿಸ್ತಾ ಇದೆಯೋ ಅದು ಅಲ್ಲಿದೆ. ಇದಮ್ ಅನ್ನೋ ಜ್ಞಾನ ಯಾವ್ದನ್ನ ಸೂಚಿಸ್ತಾ ಇದೆಯೋ ಅದಲ್ಲಿದೆ. ಹಾಗಾಗಿ ಪ್ರಮ ಅವ್ರೇನ್ ಮಾಡ್ತಾರೆ ಅಂದ್ರೆ ಆ ಪ್ರಮಾಕ್ಕೆ ವಿಷಯ ಯಾವ್ದಾಗ್ಬೇಕು, ರಜತನೇ ಅಲ್ವಾ ಎದುರುಗಡೆ ಇರೋದು. ಅಂದ್ರೆ ಮುಂದಿನ ಪ್ರಕಾರಾಂಶದಲ್ಲಿ ಯಾವ್ದಿದೆ, ರಜತತ್ವನೇ ಇದೆ. ಹಾಗಾಗಿ ಅದೇ ವಿಷಯ ಆಗ್ಬೇಕಲ್ವಾ. ಸಾಮಾನ್ಯವಾಗಿ ನಾರ್ಮಲ್ ಯಥಾರ್ಥ ಜ್ಞಾನದಲ್ಲಿ ಆದ್ರೆ ಈಗ ನೀವು ಅದೇ ಹೇಳೋದು ನಾನು. ಅದಕ್ಕೆ ನೀವು ಜ್ಯುವೆಲರಿ ಶಾಪಿಗೆ ಹೋಗಿ ಇದಮ್ಮ ರಜತಮ ಜ್ಞಾನ ಬಂದ್ರೆ ಇದಮ್ ಅನ್ನುವಂತ ಧರ್ಮಾಂಶ ಆ ಪ್ರಮಾಕ್ ವಿಷಯ ಆಗುತ್ತೆ, ಅದು ರಜತನೇ, ಆಯ್ತಾ. ಆದ್ರೆ ಭ್ರಮಸ್ಥಳದಲ್ಲಿ ಮಾತ್ರ ಏನಾಗುತ್ತೆ, ಇದಮ್ ಅಂತ ತೋರ್ತಾ ಇರೋದಕ್ಕೂ ಇದಮ್ ಅಂತ ವಸ್ತು ಇರೋದಕ್ಕೂ ಮುಂದೆ ಬರ್ತಕ್ಕಂಥ ಪ್ರಕಾರಾಂಶದಲ್ಲಿ ಇರ್ತಕ್ಕಂಥ ಏನು ಜ್ಞಾನ ಇದೆ ಅದಕ್ಕೂ ವಿರೋಧ ಇರುತ್ತೆ. ಅದರಿಂದ ಭ್ರಮ ಆಗೋದು. ಯಥಾವದ್ ವಸ್ತು ವಿಷಯಕಾರಿ ಆಗಲ್ಲ. ವಸ್ತು ಯಾವ ರೀತಿ ಇರುತ್ತೆ ಆ ರೀತಿಯಾಗಿ ತೋರ್ಸಲ್ಲ. ಅಲ್ಲಿ ಇದಮ್ ಅನ್ನೋ ಅಂಶ ಏನಿದೆ ಅದ್ ಯಾವ್ದನ್ನ ವಿಷಯಕರಿಸ್ತಾ ಇರುತ್ತೆ, ಪೂರ್ವವೃತ್ತಿಯಾದ ಪದಾರ್ಥವನ್ನು. ಪೂರ್ವವೃತ್ತಿಯಾದ ಪದಾರ್ಥ ಯಾವುದು, ಶುಕ್ತಿಕ, ಆಯ್ತಾ. ಇಲ್ಲಿ ಅವನು ಪೂರ್ವ ಪಕ್ಷ ಏನ್ ಕನ್ಫ್ಯೂಸ್ ಮಾಡ್ಕೊಂಡ ಅಂದ್ರೆ ಇದಮ್ ಅಂತ ಏನು ಸೂಚಿಸ್ತಾ ಇದೆ ಪ್ರಮಾ, ಆ ಪ್ರಮಾಕ್ ವಿಷಯ ಯಾವುದು, ಮುಂದೆ ಇರ್ತಕ್ಕಂಥ ಪ್ರಕಾರಾಂಶವೇ ಅಂದ್ರೆ ಇರ್ತವೆ. ಹಾಗಾಗಿ ರಜತತ್ವದಲ್ಲಿ ಪ್ರಮಾ ವಿಷಯತ್ವ ಬಂತಲ್ಲ. ಅದಕ್ಕೆ ನಾವು ಹೇಳೋದು ಇದಮ್ಮನ್ನಂತಹ ಏನು ಪ್ರಮಾ ಇದೆ, ಧ್ಯಾನ ಇದೆ, ಅದು ಭ್ರಮಾಸ್ಥಳದಲ್ಲಿ ಮುಂದೆ ಇರ್ತಕ್ಕಂಥ ರಜತತ್ವವನ್ನು ವಿಷಯಕರಿಸೋದೇ ಇಲ್ಲ, ಆಯ್ತಾ. ಯದಂಶೇ ವಿಷಯತ್ವ, ಯಾವ ಜ್ಞಾನಕ್ಕೆ ಯಾವ ಅಂಶದಲ್ಲಿ ವಿಷಯತ್ವ ಇದೆಯೋ ಅದನ್ನು ಸ್ವೀಕಾರ ಮಾಡಬೇಕು. ಹಾಗಾಗಿ ರಜತಕ್ಕೆ ಪ್ರಮಾ ವಿಷಯತ್ವ ಬರೋದಿಲ್ಲ. ಅಂದ್ರೆ ಇದಮ್ ಅಂತಕ್ಕಂಥ ಧರ್ಮಾಂಶ ಏನ್ ಪ್ರಮಾ ಆಗಿದೆ, ಆ ಪ್ರಮಾ ವಿಷಯತ್ವ ಅನ್ನೋದು ರಜತದಲ್ಲಿ ಬರುವುದಿಲ್ಲ. ಆಖ್ಯಾತಿ ಅಂದ್ರೆ ಇದಮ್ ಎದುರುಗಡೆ ಇರೋ ಪೂರ್ವವರ್ತಿ ಇದಮ್ ಅನ್ನೋದು ಮತ್ತೆ ರಜತಮ್ ಅನ್ನೋದು ಅದು ಕೂಡೋದಿಲ್ಲ ಅಂತ ಹೇಳೋದು ಆಖ್ಯಾತಿ ಅಂದ್ರೆ. ಅಲ್ಲ ಅಲ್ಲಿ ಬೇರೆ ಅಖ್ಯಾತಿ ಪಕ್ಷ ಅಂತಂದ್ರೆ ಜ್ಞಾನತ್ವವನ್ನು ಅಂಗೀಕಾರ ಮಾಡೋದು. ಅಂದ್ರೆ ಅಖ್ಯಾತಿ ಪಕ್ಷದಲ್ಲಿ ಅದಿದೆ, ಅಂದ್ರೆ ಬೇರೆ ಬೇರೆ ಪಕ್ಷಗಳಿದೆ. ಇದಮ್ ರಜತ ಅನ್ನೋದನ್ನ ನಿರ್ವಾಹ ಮಾಡುವಂತಹ ಅನೇಕ ಪಕ್ಷಗಳಿದೆ. ಅದ್ರಲ್ಲಿ ಒಂದು ಪಕ್ಷ ಅಖ್ಯಾತಿ ಪಕ್ಷ. ಅವ್ರೇನ್ ಹೇಳ್ತಾರೆ, ಎರಡು ಜ್ಞಾನ, ಇದು ಪ್ರತ್ಯೇಕವಾದ ಎರಡು ಜ್ಞಾನ ಅಂತ ಹೇಳ್ತಾರೆ. ದೊಡ್ಡ ವಿಷಯ ಅಷ್ಟೇ ತಿಳ್ಕೊಂಡ್ರೆ. ಕಲಧೌತತಯ ನಾಮ ರಜತಮ್ ಇತ್ಯರ್ಥ. ಶಬ್ದಸ್ಯ को अर्थाचरे कलधौतया मरकोशः तत्र प्रदत्तः श्रीनिवासतीर्थैः कलधौत इति शब्दस्य रजतम् इत्यर्थः इति प्रतिपादयितुं तत्र अमरकोशः प्रदत्तः, परन्तु शब्दस्य कः अभिप्रायः इति तत्र किमस्ति, कलेन अवयवेन धूतं शुद्धम् अवयवे अस्ति इति कारणेन कलधौतं नाम रजतम् इति. ಆಮೇಲೆ ಆಚಾರ್ಯ ಇದು ಪೂರ್ವಸ್ಮಿನ್ ಪಾಠೆ ತತ್ ನನ್ಯ ದ್ವಯಸ್ಯ ಅತ್ರ ಪ್ರಥಮ ಪಕ್ಷೆ ವಿರುದ್ಧಃ ದ್ವಿತೀಯ ಪಕ್ಷೆ ಅಭಾವಃ ಅತ್ರ ತತ್ವವಾದಿನ ಅಸ್ಮಿನ್ ಪ್ರಕಾರೇಣ ಜ್ಞಾನದ್ವಯಂ ವರ್ತತೆ. ಅದು ಪ್ರಮೇಯ, ಅದು ಸಂಶಯ ಜ್ಞಾನ, ಆಮೇಲೆ ಮಿಥ್ಯ ಭ್ರಾಂತಿ ಜ್ಞಾನ ಅಥವಾ ಇದು ಯಥಾರ್ಥ ಜ್ಞಾನ. ಅಭಾವ ಅನ್ನೋದಕ್ಕೆ ಸಂಶಯ ಜ್ಞಾನದಲ್ಲಿ ಅತಿವ್ಯಾಪ್ತಿ ಯಾಕೆ, ಅದು ಆ ಕೇಸ್ ಇಲ್ವಾ? ಬರೀ ಡೈರೆಕ್ಟ್ ಆಗಿ ಎರಡೇ ಕೇಸ್ ತಗೊಂಡಿರೋದು, ಒಂದು ಭ್ರಾಂತಿ ಅಥವಾ ಒಂದು ಯಥಾರ್ಥ ಅಂತ ಎರಡೇ ತಗೊಂಡಿರೋದು. ಸಂಶಯ ಜ್ಞಾನದ್ದು ಏನು ಅದೇ ಕವರೇ ಆಗೋದಿಲ್ವ ಅಲ್ಲಿ ವಿರುದ್ಧ ಅಥವಾ ಅಭಾವದಲ್ಲಿ? ಇಲ್ಲ ಸಂಶಯ ಜ್ಞಾನ ಅಂತ ಅದರಲ್ಲಿ ಏನು ಅತ್ಯಾಪ್ತಿ ಹೇಳಿ ಜ್ಞಾನ ದ್ವಿಧಮೇ ಯಥಾರ್ಥಮ ಇತ್ಯವ. ಅದ್ ಮೂರ್ತ ಸಂಶಯ ಅಂತ ಜ್ಞಾನ ಹೇಳೋದಿಲ್ವಾ? ಇದೆ ಅಂದ್ರೆ ಸಂಶಯ ಅಂತಂದ್ರೆ ಅದು ಪ್ರತ್ಯೇಕ ಪ್ರಕಾರ ಏನಲ್ಲ, ಅದು ಒಂದ ಯಥಾರ್ಥವಾಗಿ ಕನ್ವರ್ಟ್ ಆಗುತ್ತೆ, ಒಂದ ಯಥಾರ್ಥವಾಗಿ ಇದೆ ಅಲ್ಲಿ. ಅಂದ್ರೆ ಇದು ಹೇಳ್ತಾರೆ, ಆದ್ರೆ ಜ್ಞಾನದ ಪ್ರಕಾರ ಎರಡೇನೆ, ಯಥಾರ್ಥ ಅಸ್ತುತೆ. ಕುರ್ಮಃ ಹರೇನ್.